श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे चतुष्षष्टितमः सर्गः। स दीनो दीनया वाचा लक्ष्मणं वाक्यमब्रवीत्। शीघ्रं लक्ष्मण जानीहि गत्वा गोदावरीं नदीम्। अपि गोदावरीं सीता पद्मान्यानयितुं गता। एवमुक्तस्तु रामेण लक्ष्मणः परवीरः। नदीं गोदावरीं रम्यां जगामलघुविक्रमः। तां लक्ष्मणः तीर्थवतीं विचित्वा राममब्रवीत्। नैनां पश्यामि तीर्थेषु क्रोशतो न शृणोति मे। कं नु वा देशमापन्ना वैदेही क्लेशनाशिनी। न ह्यहं वेद तं देशं यत्र सा जनकात्मजा। लक्ष्मणस्य वचः श्रुत्वा दीनः सन्तापमोहितः रामः समभिचक्राम स्वयं गोदावरीं नदीम्। सतामुपस्थितो रामः क्व सीतेत्येवमब्रवीत्। भूतानि राक्षसेन्द्रेण वधार्हेण हृतामिति। न तां शशंसू रामाय तथा गोदावरी नदी। ततः प्रबोधिता भूतैः शंस चास्मै प्रियामिति। न तु साभ्यवदत् सीतां पृष्टा रामेण शोचता। रावणस्य तु तद्रूपं कर्माणि च दुरात्मनः। ध्यात्वा भयात्तु वैदेहीं सा नदी न शशंसताम्। निराशस्तु तया नद्या सीताया दर्शने कृतः। उवाच रामः सौमित्रिं सीतादर्शनकर्षितः। एषा गोदावरी सौम्या किञ्चिन्न प्रतिभाषते। किं नु लक्ष्मण वक्ष्यामि समेत्य जनकं वचः। मातरं चैव वैदेह्या विनातामहमप्रियम्। या मे राज्यविहीनस्य वने वन्येन जीवतः। सर्वं व्यपनयेच्छोकं वैदेही क्वनु सा गता। ज्ञातिपक्षविहीनस्य राजपुत्रीमपश्यतः। मन्ये दीर्घा भविष्यन्ति रात्रयो मम जाग्रतः। मन्दाकिनीं जनस्थानम् इमं प्रस्रवणं गिरिं। सर्वाण्यनुगमिष्यामि यदि सीता हि दृश्यते। एते मृगा महावीर्या मामीक्षन्ते मुहुर्मुहुः
वक्तुकामा इव हि मे इङ्गितान्युपलक्षये तांस्तु दृष्ट्वा नरव्याघ्रः राघवः प्रत्युवाचः क्व सीतेति निरीक्ष्यन् वै बाष्पसंवृद्धया दृशा एवमुक्ता नरेन्द्रेण ते मृगाः सहसोत्थिताः दक्षिणाभिमुखाः सर्वे दर्शयन्तो नभस्थलम् मैथिली ह्रियमाणा सा दिशं यामन्वपद्यत तेन मार्गेण धावन्तः निरीक्षन्ते नराधिपम् येन मार्गञ्च भूमिञ्च निरीक्षन्ते स्म ते मृगाः पुनर्नदन्तो गच्छन्ति लक्ष्मणेनोपलक्षिताः तेषां वचनसर्वस्वं लक्षयामास चेङ्गितम् उवाच लक्ष्मणो ज्येष्ठं धीमान् भ्रातरमार्तवत् क्व गतेति त्वया पृष्टा यथेमे सहसोत्थिताः दर्शयन्ति क्षितिं चैव दक्षिणाञ्च दिशं मृगाः साधु गच्छावहे देव दिशमेतां हि नैऋतिं यदि स्यादागमः कश्चित् आर्यावासाथ लक्ष्यते बाढमित्येव काकुत्स्थः प्रस्थितो दक्षिणां दिशं लक्ष्मणानुगतः श्रीमान् वीक्षमाणो वसुन्धराम् एवं सम्भाषमाणौ तौ अन्योन्यं भ्रातरावुभौ वसुन्धरायां पतितपुष्पमार्गमपश्यताम् तां पुष्पवृष्टिं पतितां दृष्ट्वा रामो महीतले उवाच लक्ष्मणं वीरः दुःखितो दुःखितं वचः अभिजानामि पुष्पाणि तानीमानीह लक्ष्मणा पिनद्धानीह वैदेह्या मया दत्तानि कानने मन्ये सूर्यश्च वायुश्च मेदिनी च यशस्विनी अभिरक्षन्ति पुष्पाणि प्रकुर्वन्तो मम प्रियम् एवमुक्त्वा महाबाहुं लक्ष्मणं पुरुषर्षभः उवाच रामो धर्मात्मा गिरिं प्रस्रवणाकुलम् कच्चित् क्षितिभृतां नाथ दृष्टा सर्वाङ्गसुन्दरी रामा रम्ये वनोद्देशे मया विरहिता त्वया क्रुद्धो ब्रवीद्गिरिं तत्र सिंहः क्षुद्रमृगं यथा तां हेमवर्णां हेमाभां सीतां दर्शय पर्वता यावत्सानूनि सर्वाणि न ते विध्वंसयाम्यहम् एवमुक्तस्तु रामेण पर्वतो मैथिलीं प्रति
शंसन्निव ततः सीतां नादर्शयत राघवे। ततो दाशरथी रामः उवाच च शिलोच्चयम् मम बाणाग्निनिर्दग्धः भस्मीभूतो भविष्यसि। असेव्यः सततं चैव निस्तृणद्रुमपल्लवः। इमां वा सरितं चाद्य शोषयिष्यामि लक्ष्मणा यदि नाख्याति मे सीताम् आर्यां चन्द्रनिभाननाम्। एवं स ऋषितो रामः दिधक्षन्निव चक्षुषा ददर्श भूमौ निष्क्रान्तम् राक्षसस्य पदं महत्। त्रस्ताया रामकाङ्क्षिण्याः प्रधावन्त्या इतस्ततः राक्षसेनानुवृत्तायाः मैथिल्याश्च पदान्यथा। स समीक्ष्य परिक्रान्तम् सीताया राक्षसस्य च भग्नं धनुश्च तूणी च विकीर्णं बहुधा रथम् सम्भ्रान्तहृदयो रामः शशंस भ्रातरं प्रियम्। पश्य लक्ष्मण वैदेह्याः शीर्णाः कनकबिन्दवः भूषणानां हि सौमित्रे मालानि विविधानि च। तप्तबन्धुनिकाशैश्च चित्रैः क्षतजबिन्दुभिः आवृतं पश्य सौमित्रे सर्वतो धरणीधरम्। मन्ये लक्ष्मणवैदेही राक्षसैः कामरूपिभिः भित्वा भित्वा विभक्ता वा भक्षिता वा भविष्यति। तस्या निमित्तं वैदेह्याः द्वयोर्विवदमानयोः बभूव युद्धं सौमित्रे घोरं राक्षसयोरिह। मुक्तामणिमयं चेदं तपनीयविभूषितं धरण्यां पतितं सौम्य कस्य भग्नं महद्धनुः। तरुणादित्यसङ्काशं वैडूर्यगुणिकाचितं विशीर्णं पतितं भूमौ कवचं कस्य काञ्चनम्। छत्रं शतशलाकञ्च दिव्यमाल्योपशोभितं भग्नदण्डमिदं कस्य भूमौ सम्यङ् निपातितम्। काञ्चनोरच्छदाश्चेमे पिशाचवदनाः खराः भीमरूपाः महाकायाः कस्य वा निहतारणे। दीप्तपावकसङ्काशः द्युतिमान् समरध्वजः अपविद्धश्च भग्नश्च कस्य साङ्ग्रामिको रथः। रथाक्षमात्रा विशिखाः तपनीयविभूषणाः कस्येमेऽभिहता बाणाः
प्रकीर्णा घोरकर्मणः शरावरौ शरैः पूर्णौ विध्वस्तौ पश्य लक्ष्मणा प्रतोदाभीषु हस्तो वै कस्यायं सारथिर्हतः कस्येमौ पुरुषौ व्याघ्रा शयाते निहतौ युधि चामरग्राहिणौ सौम्या सोष्णीषमणिकुण्डलौ पदवी पुरुषस्यैषा व्यक्तं कस्यापि रक्षसः वैरं शतगुणं पश्य ममेदं जीवितान्तकम् सुघोरहृदयैः सौम्या राक्षसैः कामरूपिभिः हृतामृता वा सीता सा भक्षिता वा तपस्विनी न धर्मस्त्रायते सीतां ह्रियमाणां महावने भक्षितायां हि वैदेह्यां हृतायामपि लक्ष्मणा के हि लोके प्रियं कर्तुं शक्ताः सौम्या महेश्वराः कर्तारमपि लोकानां शूरं करुणवेदिनम् अज्ञानादवमन्येरन् सर्वभूतानि लक्ष्मणा मृदुं लोकहिते युक्तं दान्तं करुणवेदिनं निर्वीर्य इति मन्यन्ते नूनं मां त्रिदशेश्वराः मां प्राप्य हि गुणो दोषः संवृत्तः पश्य लक्ष्मणा अद्यैव सर्वभूतानां रक्षसामभवाय च संहृत्यैव शशिज्योत्स्नां महान् सूर्य इवोदितः संहृत्यैव गुणान् सर्वान् मम तेजः प्रकाशते नैव यक्षा न गन्धर्वाः न पिशाचा न राक्षसाः किं नरा वा मनुष्या वा सुखं प्राप्स्यन्ति लक्ष्मणा ममास्त्रबाणसम्पूर्णम् आकाशं पश्य लक्ष्मणा निस्सम्पातं करिष्यामि ह्यद्यत्रैलोक्यचारिणाम् संनिरुद्धग्रहगणम् आवारितनिशाकरम् विप्रणष्टानलमरुद्भास्करद्युतिसंवृतम् विनिर्मथितशैलाग्रम् शुष्यमाणजलाशयम् ध्वस्तद्रुमलतागुल्मम् विप्रणासितसागरम् त्रैलोक्यं तु करिष्यामि संयुक्तं कालकर्मणा न तां कुशलिनीं सीतां प्रदास्यन्ति ममेश्वराः अस्मिन् मुहूर्ते सौमित्रे मम द्रक्ष्यन्ति विक्रमम् नाकाशमुत्पतिष्यन्ति सर्वभूतानि लक्ष्मणा मम चापगुणोन्मुक्तैः बाणजालैर्निरन्तरम् अर्दितं मम नाराचैः
ध्वस्तभ्रान्तमृगद्विजम् समाकुलममर्यादम् जगत्पश्याद्य लक्ष्मण आकर्णपूर्णैरिषुभिः जीवलोकम् दुरावरैः करिष्ये मैथिली हेतोः अपिशाचमराक्षसम् मम रोषप्रयुक्तानां सायकानां बलं सुराः द्रक्ष्यन्त्यद्य विमुक्तानाम् अतिदूरातिगामिनाम् नैव देवा न दैतेयाः न पिशाचा न राक्षसाः भविष्यन्ति मम क्रोधात् त्रैलोक्ये विप्रणासिते देवदानवयक्षाणाम् लोकाये रक्षसामपि बहुधा न भविष्यन्ति बाणौघैः शकलीकृताः निर्मर्यादानिमान् लोकान् करिष्याम्यद्य सायकैः हृतां मृतां वा सौमित्रे न दास्यन्ति ममेश्वराः तथा रूपां हि वैदेहीं न दास्यन्ति यदि प्रियां नाशयामि जगत्सर्वं त्रैलोक्यं सचराचरम् इत्युक्त्वा रोषतां राक्षः रामो निष्पीड्य कार्मुकम् शरमादाय सन्दीप्तं घोरमासीविषोपमं सन्धाय धनुषि श्रीमान् रामः परपुरञ्जयः युगान्ताग्निरिव क्रुद्धः इदं वचनमब्रवीत् यथा जरा यथा मृत्युः यथा कालो यथा विधिः नित्यं न प्रतिहन्यन्ते सर्वभूतेषु लक्ष्मण तथाहं क्रोधसंयुक्तः न निवार्योऽस्मि सर्वथा पुरेव मे चारुदतीमनिन्दिताम् दिशन्ति सीतां यदि नाद्य मैथिलीम् सदेव गन्धर्वमनुष्यपन्नगम् जगत्सशैलं परिवर्तयाम्यहम् इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 64तमः सर्गः।